मीनाक्षि देवी मलयध्वज पाण्ड्यपुत्री श्रीसुन्दरेश दयिते तव सुप्रभातम्। श्रीविष्णुसोदरि कुमारजने त्रिलोकमातः तवास्तु मधुरेश्वरि सुप्रभातम्। हालास्यनाथ इति हन्त जगत् प्रसिद्धिः पत्युस्तवास्तु यदि तस्य तु न भविष्यत्। पाणिग्रहात् शुभतरः सकलग्रहस्ते मृत्युञ्जयत्वमपि तस्य न चाभविष्यत्। पाणिग्रहात् प्रथममेष शिवीकृतोऽहं कण्ठग्रहात् तदनु मृत्युजिदस्मि जातः।